न वेदयज्ञाध्ययनैर्न दानै न च क्रियाभिर्नतपोभिरुग्रैः एवं रूपः शक्य अहम् नृलोके द्रष्टुं त्वदन्येन कुरु प्रवीर न वेद यज्ञ अध्ययनैहि न दानैहि न च क्रियाभिहि न तपोभिहि उग्रैहि एवं रूपः शक्यः अहम् नृलोके द्रष्टुं त्वत् अन्येन कुरु प्रवीरा

एवं अहन्द्रलोके <Evangrubhashyahanlokhe>, द्रष्टुम् त्वदन्येन कुरु प्रवीरा द्रष्टुम् त्वदन्येन कुरु प्रवीरा न वेदयज्ञाध्ययनैर्न दानैर्न च क्रियाभिर्न तपोभिरुग्रैः न वेदयज्ञा क्य अहं न लोके द्रष्टुं त्वदन्येन कुरु प्रवीरा एवं रूपशक्य अहं द्रष्टुं त्वदन्येन कुरु प्रवीरा न वेदयज्ञाध्ययनैर्नदानैर्नचक्रियाभिर्नतपोभिरुद्रैः एवं रूपशक्य अहं नृलोके द्रष्टुं त्वदन्येन कुरु प्रवीरा न वेदयज्ञाधेनैर्न दानैर्न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपशक्य अहं द्रष्टुं त्वदन्येन कुरु